नमस्कारः। ई-पाठशालायाः अद्यतनीयां कक्षायां भवतां समेषां ज्योतिषानुरागिणां हार्दं स्वागतं मया विधीयते। अद्य खलु यः पाठः निर्धारितः वर्तते तस्य विवरणम् इदानीं मया प्रस्तूयते। तत्र ज्योतिषगणितस्य षष्ठमपत्रस्य सूर्यसिद्धान्तः उत्तरार्धस्य प्रथमोऽयं पाठः वर्तते बिम्बसाधनम् इति नामकम्। भो छात्रा मित्राणि च, यथा वयं सर्वे जानीमः यत् कस्यापि पाठस्य रचना तु किमप्युद्देश्यं मनसि धारयित्वैव जायते। अतः अस्य पाठस्य रचना तावत् किमर्थं जाता, तत्र कानि उद्देश्यानि अस्य मूले सन्ति तान्यत्र मया उपस्थाप्यन्ते। तत्र सर्वप्रथमं बिम्बसाधनम् इति पाठस्याध्ययनेन छात्राः रविचन्द्रबिम्बयोः प्रमाणं ज्ञास्यन्ति। अर्थात् तत्र रविबिम्बस्य चन्द्रबिम्बस्य च प्रमाणं कियन्मितं वर्तते इत्यस्मिन् विषये छात्राः प्रवीणाः भविष्यन्ति। तदनन्तरं च बिम्बप्रमाणसाधनेऽपि छात्राः सक्षमाः भविष्यन्ति। अर्थात् रविचन्द्रयोः बिम्बस्य प्रमाणं कियन्मितं भवति, तस्य साधनं कथं कर्तव्यं, तत्र साधनस्य कः विधिः वर्तते इत्यस्मिन् विषये छात्राः चतुराः भविष्यन्ति। तथा च एवमेव प्रकारेण भूभाप्रमाणज्ञाने तस्याः भूभायाः साधने च छात्राः दक्षाः भविष्यन्ति। तत्र कियन्मितं प्रमाणं वर्तते भूभायाः, कथं च साधनं कर्तव्यम् इत्यस्मिन् विषये छात्राः प्रवीणाः भविष्यन्ति। एवमेव ग्रहणगणितसाधनेऽपि छात्राः प्रविष्टाः भविष्यन्ति। यतोहि ग्रहणगणितसाधनार्थं बिम्बसाधनं तु अत्यावश्यकं वर्तते। सर्वप्रथमं बिम्बसाधनमेव कर्तव्यमस्माभिः। अतः बिम्बसाधनविधेः ज्ञानेन ग्रहणगणितसाधनेऽपि छात्राः दक्षाः भविष्यन्ति। एवमेव प्रकारेण भूभाबिम्बसाधनगणितमपि छात्राः कर्तुं प्रभविष्यन्ति। यतोहि भूभाबिम्बसाधनगणितमपि आवश्यकं वर्तते ग्रहणगणितक्रियायाम्। अतः अस्मिन् विषयेऽपि छात्राः प्रवीणाः भविष्यन्ति। भो छात्रा, अद्य आर्षग्रन्थस्य सूर्यसिद्धान्तस्य उत्तरभागः अस्माभिः पठ्यते। तत्र ग्रहणसाधनगणितं विशेषेण वर्णितं वर्तते। अस्य ज्योतिषशास्त्रस्य प्रत्यक्षत्वसिद्धिरपि ग्रहणेनैव सम्भाव्यते। देदीप्यमानग्रहबिम्बस्याच्छादनं यदा केनचिदन्येन ग्रहेण क्रियते तदा ग्रहणं जायते। वस्तुतः रविचन्द्रयोः बिम्बं भूच्छाया च परस्परं ग्रहणस्य हेतवः सन्ति। अतः तत्र सर्वप्रथमं रविचन्द्रयोः बिम्बसाधनं भूभासाधनं च कर्तव्यम्। रविचन्द्रयोः बिम्बसाधनार्थं ग्रहणसम्भावनायाः कथनं सुकरं भवति। तथा च गणितागतं बिम्बमानं यदा शुद्धं भवति तदा ग्रहणं शुद्धरूपेण वक्तुं शक्यते। अतः गणितागतं बिम्बमानं तु शुद्धं भवेत् इति तु सर्वावश्यकं वर्तते। तत्र तावत् शाब्दिकव्युत्पत्त्या गृह्यते स्वाश्रयाभिमुखम् आकृष्यते ग्राहकबिम्बेन ग्राह्यबिम्बं यत्र इति ग्रहणपरिभाषा कथिता वर्तते अस्माकं शास्त्रे। तथा च अन्यत्रापि गृह्यते अनेन इति व्युत्पत्त्या ग्राहकबिम्बं यदा ग्राह्यबिम्बं गृह्णाति तदा ग्रहणं सम्भाव्यते। अत्र ग्रहणे ग्राह्यग्राहकबिम्बयोर्योगो अवश्यं भावी वर्तते। तयोरन्तराभावे एव योगो सम्भाव्यते। अत एव ग्राह्यग्राहकबिम्बयोः अन्तराभावत्वं नाम ग्रहणत्वं। तत्र पूर्वापरयाम्योत्तरन्तराभावत्वमेव तयोः अन्तराभावत्वं भवति। अर्थात् तयोरन्तराभावत्वे पूर्वापरान्तरस्य याम्योत्तरान्तरस्य च सर्वथा अभावो जायते पूर्णग्रहणकाले। तत्र चन्द्रग्रहणे चन्द्रबिम्बस्य ग्रहणत्वात् ग्राह्यश्चन्द्रः तथा च राहुसंज्ञया प्रसिद्धा भूच्छाया तत्र ग्राहकत्वं निर्वहति। एवमेव प्रकारेण रविग्रहणे च रविबिम्बस्य ग्रहणत्वात् ग्राहको रविः ग्राहकश्च चन्द्रः भवति। वस्तुतः चन्द्रादिग्रहे स्वगतप्रकाशाभावात् रविकिरणसंयोगवशादेव प्रकाशत्वाच्च चन्द्रबिम्बे यावति प्रदेशे रविकिरणाः लगन्ति तावान् भागः तु समुज्ज्वलः, तदितरः अवशिष्टः भागश्च
तमोरूपः भवति। अथ योऽयं रविः वर्तते प्रकाशकः तस्य सर्वतः प्रसरणशीलाः किरणाः सूर्याल्पमानकेन भूबिम्बेनावरुद्धा आकाशे एकां तमोमयीं सूचीम् उत्पादयन्ति। स एव तमोरूपो राहुः अस्माकं शास्त्रे कथितः। स एव भूभा। तेनैव तदपेक्षया अल्पबिम्बश्चन्द्रः गृह्यते। एवं हि सूर्यग्रहणे चन्द्रः ग्राहकरूपेण वर्तते। तदा रविचन्द्रौ सर्वांशतया समौ भवतः सूर्यग्रहणे तदा रविकक्षातः चन्द्रकक्षायाः अधः स्थितत्वात् सूर्यग्रहणे चन्द्रः रविभूबिम्बयोर्मध्यगतो भवति। तदानीं भूवासिनां दृष्टिसूत्रगतश्चन्द्रबिम्बं रविबिम्बदर्शने बाधको जायते। अतएव कक्षयोर्भेदत्वात् अधोगतचन्द्रबिम्बेनाच्छादितस्य रविबिम्बस्य अदर्शनात् तदा रविग्रहणं सम्पद्यते। अत्र वस्तुतः रविचन्द्रबिम्बयोः परस्परमध्यगतत्वात् एकस्य अदर्शनं भवति। तत्र कारणं तु रविबिम्बस्य चन्द्रबिम्बस्य भूभायाश्च बिम्बमानानि भिन्नभिन्नानि सन्तीति। चन्द्रबिम्बापेक्षया रविबिम्बं भूभामानं च अधिकं विद्यते। अतस्तेषां साधनम् अस्माकं कृते अभीष्टं वर्तते। सूर्यसिद्धान्ते तत्र रविचन्द्रयोः बिम्बप्रमाणकं योजनात्मकं चन्द्रग्रहणाधिकारे वर्णितम् अस्ति। सूर्यग्रहणे चन्द्रकक्षायां रविबिम्बव्यासं साध्यते। सूर्यस्य बिम्बव्यासप्रमाणं तु 6,500 योजनानि विद्यते। तथा च चन्द्रस्य मध्यमबिम्बव्यास 80,400 योजनानि वर्तते। अस्मिन् पाठे रविचन्द्रयोः मध्यमबिम्बव्यासमानात् स्पष्टबिम्बव्यासमानानि अस्माभिः साध्यन्ते। तयोः बिम्बमाने साधयित्वा भूभाबिम्बमानसाधनं च करिष्यते। एवं प्रकारेण अस्य पाठस्य विषयः वृत्तचित्रमाध्यमेन इदानीं प्रदर्श्यते। तत्र बिम्बसाधनमिति पाठनाम। पाठेऽस्मिन् मध्यमरविबिम्बकथनं तथा च तदनन्तरं स्पष्टरविबिम्बसाधनम् एवमेव प्रकारेण मध्यमचन्द्रबिम्बकथनं तथा च स्पष्टचन्द्रबिम्बसाधनं तथा च भूभाबिम्बसाधनम् अभीष्टं वर्तते। तत्र तावत् विषयेऽस्मिन् मूलश्लोकः वर्तते सूर्यसिद्धान्ते यत् 6,600 योजनानि विवस्वतः विष्कम्भो मण्डलस्येन्दोः 6,400 स्फुटस्वभुक्त्या गुणितौ मध्यभुक्त्योद्धृतौ स्फुटौ रवेः स्वभगणाभ्यस्तः शशाङ्कभगणोद्धृतः शशाङ्ककक्षागुणितौ भाजितो वार्ककक्षया विष्कम्भश्चन्द्रकक्षायां तिथ्याप्ता मानलिप्तिकाः। अत्र एषु श्लोकेषु रविचन्द्रयोः बिम्बयोजनानि कथितानि सन्ति। ततश्च तयोः स्फुटीकरणगणितं च वर्णितं वर्तते। तत्र व्याख्या अवसरे तावत् 6,000 सार्धानि नाम सहस्रार्धेन सहितानि 6,000 योजनानि विवस्वतः अर्थात् सूर्यस्य मण्डलस्य नाम बिम्बगोलस्य विष्कम्भः अर्थात् मध्यमव्यासमानं विद्यते। एवमेव प्रकारेण चन्द्रस्य मध्यमबिम्बव्यासः 80,400 नाम 80,400 योजनात्मकं वर्तते। तत्र स्फुटस्वभुक्त्या नाम स्वस्पष्टगत्या गुणितौ मध्यभुक्त्या अर्थात् स्वस्वमध्यगत्या उद्धृतौ भक्तौ तदा स्फुटौ नाम ग्रहणगणितोपयोगिनौ भवतः। अथ च रवेः नाम सूर्यस्य मध्यमः विष्कम्भः स्वकीयभगणाभ्यस्तः अर्थात् पाठपठितमहायुगीयस्वभगणैः गुणितः तथा च शशाङ्कभगणोद्धृतः अर्थात् महायुगीयचन्द्रभगणैर्भक्तः तदा वा अथवा रवेर्विष्कम्भः शशाङ्ककक्षया अर्थात् चन्द्रस्य योजनात्मिकया कक्षया गुणितः तथा च अर्ककक्षया अर्थात् योजनात्मकरविकक्षया भक्तः तदा चन्द्रकक्षायां सूर्यस्य परिणतः विष्कम्भः अर्थात् बिम्बव्यासः भवति। ततः तिथिभिः नाम 15 भक्तादाप्ताः याः ताः
सूर्यबिम्बकलाः भवन्ति, अर्थात् लब्धिः सूर्यबिम्बकलातुल्या भवति। अत्र सरलार्थः तावत् वर्तते श्लोकस्यास्य यत् सूर्यसिद्धान्तोक्तरीत्या रविबिम्बव्यासप्रमाणं तु 6,500 योजनानि विद्यते। चन्द्रस्य च बिम्बव्यासमानं तावत् 80,400 योजनानि विद्यते। एतौ द्वौ रविचन्द्रयोर्बिम्बव्यासौ स्वस्पष्टगत्या गुणितौ तथा च स्वमध्यमगत्या विभाजितौ तदा ग्रहणगणितोपयोगिनौ स्फुटौ बिम्बव्यासौ भवतः। सूर्यस्य स्फुटबिम्बव्यासः स्वकीयमहायुगीयभगणैर्गुणितः तथा च महायुगीयचन्द्रभगणैर्भक्तः तदा चन्द्रकक्षायां रवेः बिम्बव्यासः जायते, अर्थात् चन्द्रकक्षानुरोधेन रवेर्बिम्बव्यासः अस्माभिः लभ्यते। अथवा रवेः स्फुटबिम्बव्यासः चन्द्रस्य योजनात्मिकया कक्षया गुणितः तथा च रविकक्षया भक्तश्चेदपि चन्द्रकक्षायां रविबिम्बव्यासो लभ्यते, तत्र कोऽपि अन्तरं न वर्तते द्वयोः मध्ये। अथ च स्फुटरविबिम्बव्यासः चन्द्रबिम्बव्यासो वा 15 तस्य लब्धिः बिम्बकलाः भवन्ति, अर्थात् चन्द्रकक्षापरिणतः रविबिम्बव्यासः 15 तदा चन्द्रकक्षायां रविबिम्बमानं स्यात्। अत्र उदाहरणमाध्यमेन तावत् मया प्रस्तूयते। अत्र बिम्बव्यासमानसाधनार्थं सूर्यसिद्धान्ते मध्यमरविबिम्बव्यासः 500-600 योजनानि तथा च चन्द्रबिम्बव्यासः तु 80-400 योजनानि कथितानि। इदं तु मध्यमबिम्बव्यासमानं वर्तते। स्पष्टं मानं तु गणितागतरीत्या भिन्नं भवति। अथ स्पष्टमानसाधनार्थमयम् आयासः अस्माभिः क्रियते यत् तत्र मध्यमरविबिम्बव्यासः मध्यमचन्द्रबिम्बव्यासः तु वर्णितः। एवमेव प्रकारेण युगरविभगणाः सन्ति 4 3 2 0 चतुष्कम्। एवमेव युगचन्द्रभगणाः सन्ति 5 7 7 5 3 3 3 6 मिताः। तथा च रविकक्षाप्रमाणं वर्तते 4 3 3 1 5 0 2। तथा च चन्द्रकक्षाप्रमाणं तावत् वर्तते 3 2 4 0 3। मध्यमा रविगतिः वर्तते 49 कला 0.8 विकला तथा च मध्यमचन्द्रगतिः वर्तते 800 कलातुल्या। अत्र स्पष्टरविबिम्बव्यासः अस्माभिः साध्यते चेत् स्पष्टरविगतिः मध्यमरविबिम्बव्यासेन गुणिता मध्यमरविगत्या च भाजिता चेत् लब्धिः भवति स्पष्टरविबिम्बव्यासः। तत्र अनुपातः भवति यत् यदि मध्यमरविगतौ मध्यमरविबिम्बव्यासः लभ्यते तदा स्पष्टरविगतौ किं तत्र स्पष्टरविबिम्बव्यासः लभ्यते। एवमेव प्रकारेण स्पष्टचन्द्रबिम्बव्यास आनयनावसरे स्पष्टचन्द्रगतिः मध्यमचन्द्रबिम्बव्यासेन गुणिता मध्यमचन्द्रगत्या च भाजिता तदा लब्धिः जायते स्पष्टचन्द्रबिम्बव्यासः। तत्रापि मध्यमचन्द्रगतौ यदि मध्यमचन्द्रबिम्बव्यासः लभ्यते तदा स्पष्टचन्द्रगतौ किम् इति स्पष्टचन्द्रबिम्बव्यासः लब्धिः भवति। तदनन्तरं च चन्द्रकक्षायां रविबिम्बव्यासः कथं साधनीयः इत्येतदर्थम् अनुपातः क्रियते यत् रविभगणाः स्पष्टरविबिम्बव्यासेन गुणिताः चन्द्रभगणैः च भाजिताः तदा लब्धिः भवति चन्द्रकक्षायां रविबिम्बव्यासः। अर्थात् एवमेव प्रकारेण तत्र चन्द्रकक्षायां रविबिम्बव्यासस्य अपरः अनुपातः वर्तते यत् चन्द्रकक्षा स्पष्टरविबिम्बव्यासेन गुणिता रविकक्षया च भाजिता तदा लब्धिः भवति चन्द्रकक्षायां रविबिम्बव्यासः। तत्रापि रविकक्षायां यदि रवि स्पष्टबिम्बव्यासः लभ्यते तदा चन्द्रकक्षानुरोधेन चन्द्रकक्षायां रविबिम्बव्यासः लभ्यते। ततः रविचन्द्रबिम्बयोः कलाकरणार्थम् आयासः क्रियते यत् स्पष्टरविबिम्बव्यासः 15 तदा लब्धिः भवति रविबिम्बकलाः। एवमेव प्रकारेण स्पष्टचन्द्रबिम्बव्यासः 15 भाजितः
तदा लब्धिः भवति चन्द्रबिम्बकलाः। एवं प्रकारेण चन्द्रकक्षा परिणतः रविबिम्बव्यासः 15 सति चन्द्रकक्षायां रविबिम्बात्मकं मानं भवति। अत्र इदम् अवधेयं यत् मध्यमबिम्बव्यासः भगणाः कक्षाप्रमाणं मध्यमगतिश्च अस्माकं ग्रन्थे कथितं वर्तते। स्पष्टगतिरेव अत्र अस्माभिः विज्ञेया। अत्र का उपपत्तिः वर्तते अस्य तावत् आकाशस्थ ग्रहबिम्बगोलस्य यावान् प्रदेशो अस्मदादिभिर्दृश्यते स एव अस्माकं गणितोपयुक्तः वास्तवः ग्रहबिम्बः अर्धाल्पः भवति, न तु अर्धाधिकः। परन्तु अस्माकं प्राचीनाः ग्रहबिम्बानाम् अर्धभागं दृश्यमङ्गीकृत्य ग्रन्थान् अकार्षुः। तदानीमयं स्वल्पान्तरदोषाभास इति। तत्र तावत् ग्रहबिम्बव्याससाधनार्थम् आदौ दृष्टिस्थानात् ग्रहबिम्बकेन्द्रान्तं दृक्सूत्रं करणः यथा क्षेत्रेऽस्मिन् द्रिके इत्यनेन सूचितः, तथा च दृष्टिस्थानात् बिम्बस्पर्शरेखा भवति कोटिः द्रिस्प इति तुल्या, बिम्बव्यासार्धं च भवति भुजः के स्प इत्यनेन सूचितः। अस्मिन् त्रिभुजे स्पर्शरेखा बिम्बव्यासार्धरेखाभ्याम् उत्पन्नः कोणः 90° कोण द्रिस्प के इति तुल्यः भवति। दृष्टिसूत्रस्पर्शरेखाभ्याम् उत्पन्नो बिम्बार्धकला कोण स्प द्रि के इत्यनेन सूचिता। अतः यदि त्रिज्यया दृक्सूत्रं लभ्यते तदा बिम्बकलार्धज्यया किम् इति त्रैराशिकानुपातेन कोणानुपातेन बिम्बयोजनव्यासार्धं लभ्यते। अर्थात् दृष्टिकर्णः स्पष्टबिम्बार्धज्यया गुणितः त्रिज्यया च भाजितः लब्धिः के स्प इति तुल्यार्थात् बिम्बव्यासार्धं भवति लब्धिः। अत्रापि बिम्बार्धकलानाम् अल्पत्वात् तज्ज्याचापयोः अभेदाङ्गीकरणात् बिम्बव्यासार्धं भवति दृष्टिकर्णः स्पष्टबिम्बकलार्धम् इत्यनेन गुणितः त्रिज्यया च भाजितः। एतदेव द्विगुणितं स्पष्टः बिम्बयोजनव्यासः भवति। व्यासार्धं द्विगुणितं जायते स्पष्टबिम्बयोजनव्यासः। अर्थात् दृष्टिकर्णः स्पष्टबिम्बकलार्धेन गुणितः त्रिज्यया च भाजितः। अत्रापि स्वल्पान्तरात् तावत् दृष्टिकर्णस्पष्टकर्णयोर्मध्ये अभेदः स्वीकृतः। अर्थात् दृष्टिकर्णतुल्यः एव स्पष्टकर्णः यदि वर्तते तदा अस्माभिः अनुपातः क्रियते यत् स्पष्टबिम्बव्यासस्य मानं तावत् भवति स्पष्टकर्णगुणितस्पष्टबिम्बकला त्रिज्यया भाजिता। एतत्तु प्रथमं समीकरणम्। एवमेव यदा ग्रहः मध्यकर्णाग्रे स्वमध्यकक्षागतो भवति तदा मध्यमयोजनबिम्बव्यासः भवति मध्यमकर्णगुणितमध्यमबिम्बकला त्रिज्यया च भाजिता इति द्वितीयं समीकरणम्। अत्र अनयोः द्वयोः ए बी इत्यनेन सूचितयोः समीकरणयोः सम्बन्धः तावत् भवति मध्यमबिम्बव्यासेन भाजितः स्पष्टबिम्बव्यासः। एतस्य मानं तु भवति स्पष्टकर्णेन गुणितस्पष्टबिम्बकला त्रिज्यया भाजिता इति प्रथमा लब्धिः। तथा च मध्यमबिम्बकलया गुणितः मध्यमकर्णः त्रिज्यया भाजितः इति द्वितीया लब्धिः। प्रथमा लब्धिः द्वितीयया लब्ध्या भाजिता। तत्र तावत् समीकरणस्वरूपं जायते यत् स्पष्टकर्णगुणितस्पष्टबिम्बकला इति प्रथमा लब्धिः, मध्यमकर्णगुणितमध्यमबिम्बकला इति द्वितीया लब्धिः, प्रथमा लब्धिः द्वितीयलब्ध्या भाजिता। तत्रापि स्वल्पान्तरात् स्पष्टकर्णतुल्य एव मध्यमकर्णः चेत् स्वीक्रियते तदा स्पष्टबिम्बव्यासः मध्यमबिम्बव्यासेन भाजितः। एतस्य मानं स्पष्टबिम्बकला मध्यमबिम्बकलया भाजिता एतस्य मानं च तुल्यं भवति। अर्थात् एतेन व्यासयोर्निष्पत्तिः बिम्बयोर्निष्पत्तिः समुपपद्यते। अथ पुनः क्षेत्रेऽस्मिन् द्रिस्पके अस्मिन् त्रिभुजे त्रिकोणमित्या तावत् बिम्बकलार्धज्य यदि साध्यते तदा अस्याः मानं भवति कर्णेन भाजितं त्रिज्यया च गुणितं व्यासार्धं। स्वल्पान्तरात् तत्र ज्याचापयोः अभेदात् इदमेव द्विगुणितं जातं बिम्बात्मकं कलामानम्। अर्थात् बिम्बव्यासः त्रिज्यया गुणितः कर्णेन च भाजितः तदा लब्धिः भवति बिम्बकलामानम्।
अस्मिन् स्वरूपे कर्णस्याल्पत्वे बिम्बमानम् अधिकं कर्णस्याधिक्ये च बिम्बमानं लघु भवति। अर्थात यदि उच्चस्थाने ग्रहे बिम्बमानम् अल्पं भवति, नीचस्थाने च ग्रहे सति बिम्बमानं महदिति सिद्ध्यति। परमोच्चस्थाने तावत् ग्रहे गतिर्मन्दा भवति, नीचस्थाने ग्रहे गतिर्महती भवति इति गतिफलवासनाविदाम् अतिरोहितम् एव। अतः बिम्बयोर्निष्पत्तितः तद्गत्योः निष्पत्तिः समासिद्धा। अर्थात मध्यम बिम्बकला इत्यनेन भाजिता स्पष्टबिम्बकला इत्यस्य मानं भवति मध्यमगत्या भाजिता स्पष्टा गतिः। तथा च पूर्वमस्माभिः साधितं यत् मध्यमबिम्बव्यासेन भाजितः स्पष्टबिम्बव्यासः इत्यस्य मानं भवति मध्यमबिम्बकलया भाजिता स्पष्टबिम्बकला। इदानीं मध्यमबिम्बकलया भाजिता स्पष्टबिम्बकला इत्यस्य मानं भवति मध्यमगत्या भाजिता स्पष्टगत्या। अतः वयं वक्तुं शक्नुमः यत् मध्यमबिम्बव्यासेन भाजितः स्पष्टबिम्बव्यासः इत्यस्य मानं भवति मध्यमगत्या भाजिता स्फुटगत्या। तत्र किमप्यन्तरं न भवति। अतः वयं वक्तुं शक्नुमः यत् स्पष्टबिम्बयोजनव्यासः भवति स्पष्टगत्या गुणितः मध्यमबिम्बव्यासः मध्यमगत्या च भाजितः। अर्थात् त्रैराशिकानुपातः अत्र भवति यत् यदि मध्यमगतौ मध्यमबिम्बव्यासः लभ्यते तदा स्पष्टगतौ किं, तदा अस्माकं लब्धिः भवति स्पष्टबिम्बयोजनव्यासः। अतः रविचन्द्रयोः पठितौ बिम्बयोजनव्यासौ स्वस्पष्टगत्या गुणितौ मध्यगत्या भक्तौ स्फुटौ बिम्बयोजनव्यासौ स्तः इत्युपपन्नं जातम्। अत्रापि बिम्बव्यासार्धं त्रिज्यया गुणितं कर्णेन भाजितम् अस्मिन् स्वरूपे तत्तत् स्थाने कर्णस्य अनेकरूपत्वे कलात्मकं बिम्बीयमानं भिन्नं भिन्नं प्रत्यक्षसिद्धम् एव। अपि च तत्र स्पष्टगत्या गुणितः मध्यमबिम्बव्यासः मध्यमगत्या च भाजितः। अत्रापि स्पष्टगतेः वैषम्यात् स्पष्टयोजनात्मकं बिम्बमानमपि सर्वदा नैकरूपं सिद्ध्यति, यतो हि स्पष्टगतिः भिन्ना भिन्ना भवति। अतः स्पष्टगत्याभिप्रायिकं स्पष्टयोजनात्मकं बिम्बमानमपि तदा तुल्यं न भवति। आधुनिकाः तु वेदेन ग्रहाणां बिम्बेष्वपि दीर्घवृत्ताकारत्वं निर्णीतवन्तः। तथात्वे दृष्टिस्थानात् कृतबिम्बस्पर्शरेखासु बिम्बकेन्द्रात् लम्बसूत्राणाम् अतुल्यत्वेपि व्यवहारे तु सुखार्थम् अभीष्टकाले तुल्यत्वं स्वीकुर्वन्तीत्यत्र वस्तुतः अदोषः। अथ आनीत रविबिम्बयोजनव्यासः चन्द्रकक्षायां कियान्। एतदर्थं यदि रविकक्षायाम् आनीत रविबिम्बयोजनव्यासः तदा चन्द्रकक्षायां कियानिति त्रैराशिकानुपातेन पुनः चन्द्रकक्षापरिणतः रविबिम्बयोजनव्यासः भवति चन्द्रकर्णेन गुणितः स्पष्टरविबिम्बव्यासः रविकर्णेन च भाजितः। अनेन शशाङ्ककक्षा गुणितो विहृतो वार्ककक्षया इति उपपद्यते। वस्तुतः ग्रहस्य चक्रैर्विहृता खकक्षा भवेत् स्वकक्षा निजकक्षिकायाम् इति भास्करोक्तेः चन्द्रकक्षा भवति चन्द्रभगणैः भाजिता खकक्षा। एवमेव प्रकारेण रविकक्षायाः मानं भवति रविभगणैः भाजिता खकक्षा। अतः अनयोः उत्थापनेन प्रथमस्वरूपे तावत् चन्द्रकक्षायां रविबिम्बव्यासः भवति स्पष्टरविव्यासः गुणिता खकक्षा गुणितः रविभगणाः। तथा च लब्धिः खकक्षा गुणित चन्द्रभगणैः भाजिता। तदा लब्धिः भवति तुल्या चन्द्रभगणैः भाजितः रविभगणैः च गुणितः स्पष्टरविव्यासः। एवं प्रकारेण अत्र रवेः स्वभगणाभ्यस्त शशाङ्कभगणोद्धृत इत्युपपद्यते। अथ च चन्द्रकक्षापरिणत रविबिम्बव्यासस्य कलात्मकमानस्य ज्ञानार्थमिदमायासः पुनः क्रियते यत् चान्द्री सहस्रगुणिता जिनरामसङ्ख्या
इति भास्करोक्तेः चन्द्रकक्षायाः मानं भवति 3 2 4 0 3 इति तुल्यं योजनात्मकं मानं भवति। तथा च कक्षायां कलाः भवन्ति 600 एकविंशतिसहस्रमिता। अतः एका कला भवति तत्र चन्द्रकक्षायां कलानां भागं यदि दीयते तदा 3 2 4 0 3 इति 2 1 6 0 2 इत्यनेन भाजितं तदा लब्धिः भवति 15 योजनात्मकम्, अर्थात् 15 योजनैः सम्पद्यते। ततः यदि 15 योजनैः एका कला लभ्यते तदा चन्द्रकक्षा परिणत सूर्यबिम्बव्यासयोजनैः का इति अनुपातेन चन्द्रकक्षायां रविबिम्बकला लभ्यन्ते, अर्थात् रूपगुणित स्पष्ट रविव्यासयोजनं 15 भक्तं। वस्तुतः व्यासस्य चापमानेन बिम्बकलामानम् उचितं, परं च अत्र बिम्बमानस्य अल्पत्वात् स्वल्पान्तरात् ज्याचापयोः अभेदम् अङ्गीकृत्य बिम्बव्यासवशात् उत्पन्नकलामानमेव अङ्गीकृतम् इत्युपपन्नं सर्वम्। अथ तदनन्तरं दृश्यबिम्बव्यासार्धसाधनं कथं कर्तव्यं तावत् दृष्टिस्थानात् ग्रहबिम्बपर्यन्तं सामान्यरीत्या ग्रहणे वा यद्बिम्बं नेत्राभ्याम् अस्माभिः अवलोक्यते तस्य कियान् भागस्यावलोकनं भवतीति कथनमप्यावश्यकं वर्तते। पूर्वोक्तविषये तु बिम्बव्याससाधनं तत्कलाकरणं च कथितं, किन्तु तस्य कियान् भागः दृश्यते इति विषयोऽत्र कथ्यते। तदर्थम् आयासः तत् निर्दृष्टिः चिह्नात् ग्रहबिम्बस्य स्पर्शरेखा विधेयास्ते यत्र लग्नाः तत्तद्बिन्दुबद्धसूत्रस्य वृत्तत्वं तदेव भवति बिम्बमानं। यथा क्षेत्रेऽस्मिन् द्रष्टव्यं तावत् द्रि क इति तुल्यं गर्भदृष्टिसूत्रं भवति, अयमेव करणः। तथा च द्रि इ तुल्यं पृष्ठदृष्टिसूत्रं भवति, कोटितुल्यम्। एवमेव क इ क इति तुल्यं बिम्बव्यासार्धं भुजतुल्यं भवति। एवं प्रकारेण दोः कोटियोगात् करणे लम्बः अ ल इ ल इदमेव बिम्बव्यासार्धं भवति। इदमेव बिम्बव्यासार्धं द्विगुणितं सत् अ इ इति दृश्य बिम्बव्यासः, अर्थात् दृश्यात्मक भागस्य बिम्बस्य व्यासः भवति अयम्। एवमेव प्रकारेण योजनमण्डलार्धं तावत् क इ तुल्य क प तुल्य क अ तुल्य क ब, तथा च दृक्सूत्रं भवति द्रि क इति तुल्यम्। एवं प्रकारेण अथ यतो हि द्रि प गुणित द्रि ब इत्यस्य मानं द्रि क वर्गतुल्यं भवति, परन्तु द्रि प इत्यस्य मानं तु द्रि क धन क प तुल्यं। तथा च द्रि सु इति योजनमण्डलार्धयुतम् अस्य मानं भवति। एवमेव प्रकारेण द्रि ब इत्यस्य मानं भवति ब क इत्यनेन विरहित द्रि क इति मानम्, अर्थात् तावत् योजनमण्डलार्धेन रहितं दृक्सूत्रतुल्यं भवति अस्य मानम्। अतः अत्र द्रि प गुणित द्रि ब इत्यस्य मानं भवति दृक्सूत्रम् अनेन योजितं योजनमण्डलार्धम्। एवमेव प्रकारेण दृक्सूत्रम् अनेन विरहितं योजनमण्डलार्धम् अनयोः परस्परगुणनम् एतत्तुल्यं भवति। एवं प्रकारेण द्रि इ इत्यस्य वर्गं भवति द्रि अ इत्यस्य वर्गतुल्यम्, अर्थात् स्प वर्गतुल्यं भवति। अथ यतो हि दृक्सूत्रयोजनमण्डलार्धयोग दृक्सूत्रयोजनमण्डलार्ध अन्तरं परस्परगुणितम् अस्य वर्गमूलतुल्यं मानं भवति द्रि इ इत्यस्य। द्रि इ तुल्यमेव द्रि अ इति स्पर्शरेखा भवति। अथ क ल इ क द्रि इ इत्यनयोः द्वयोः त्रिभुजयोः साजात्यात् पुनः अनुपातः क्रियते यत् द्रि इ इत्यनेन गुणित क इ द्रि क इत्यनेन भाजितम्, अर्थात् योजनमण्डलार्धं स्पर्शरेखया गुणितं गर्भीयदृक्सूत्रेण भाजितं तदा लब्धिः भवति इ ल तुल्या। इदमेव दृश्यबिम्बव्यासार्धं तद्विगुणितं तु सकलं व्यासमानम् अ इ तुल्यं भवति। अथ दृष्टिस्थानतः रेखाकरणेन यदर्धाल्पबिम्बं बिम्बखण्डरूपमस्माभिः अवलोक्यते तत्तु तथा न दृश्यते स्फुटतया लोकैः। बिम्बस्य दूरगतत्वात् स्थालीतलमेव सर्वैः तत्र अवलोक्यते।
अथ भूभाबिम्बसाधनं कथं कर्तव्यं तत्र तावत् रविचन्द्रयोः बिम्बव्यासप्रमाणमुक्त्वा भूभाबिम्बसाधनं कथितम् आचार्यैः। रविचन्द्रयोः बिम्बज्ञानात् भूभासाधनम् अभीष्टं भवति। अनेन चन्द्रग्रहणविषयकं गणितं स्फुटीभवति। तदर्थम् आर्षग्रन्थे सूर्यसिद्धान्तेऽस्मिन् मूलश्लोकाः सन्ति यत् स्फुटेन्दुभुक्तिर्भूव्यासगुणिता मध्ययोद्धृता लब्धं सूची महिव्यास स्फुटार्कश्रवणान्तरम्। मध्येन्दुव्यासगुणितं मध्यार्कव्यासभाजितं विशोध्य लब्धं सूच्यां तु तमोलिप्तास्तु पूर्ववत् इत्यनयोः श्लोकयोः रविकिरणवशादुत्पन्नायाः भूच्छायायाः नाम भूभायाः बिम्बसाधनं प्रदर्शितं वर्तते। तत्र व्याख्यावसरे तावत् स्पष्टा चन्द्रस्य गतिः नाम चन्द्रस्य स्पष्टा गतिः भूव्यासगुणिता अर्थात् भूव्यासप्रमाणेन नाम योजनानि शतान्यष्टौ इत्युक्तेन गुणिता मध्यया तथा च चन्द्रस्य या मध्या गतिः वर्तते तया भक्ता तदा लब्धं यत् सा तु सूचिसंज्ञा भवति। अथ महिव्यासस्फुटार्कश्रवणान्तरं नाम भूव्यासस्य स्फुटार्कश्रवणस्य अर्थात् पूर्वोक्त स्पष्ट रविव्यासस्य च यत् योजनात्मकमन्तरं वर्तते तत्तु मध्येन्दुव्यासगुणितम् अर्थात् मध्यमो यश्चन्द्रबिम्बव्यासः सहाशीत्याचतुश्शतम् एवं प्रकारेण वर्णितः तेन गुणितं मध्यार्कव्यासेन अर्थात् सार्धानि षट्सहस्राणि इत्यनेन भाजितं तदा यल्लब्धं तत्तु पूर्वसाधितायां सूच्यां विशोध्य नाम ऊनीकृत्य शेषतुल्यम् अंधकारमयं योजनात्मकं भूच्छाया व्यासमानं भवति। ततः भूभाबिम्बस्य कलात्मकं मानं तु पूर्ववत् तिथ्याप्ता मानलिप्तिका इत्यनुसारेण साध्यनीया। अत्र का उपपत्तिः वर्तते भूभाबिम्बसाधनस्य तावत् रविकिरणाभिमुखं गतस्य भूबिम्बस्य तस्य विरुद्धदिशि तमोमयी या छाया भवति सा एव भूभा। तत्र प्रकाशकस्य नाम सूर्यबिम्बस्य भूबिम्बान् महत्वात् सा भूभा वृत्ताधारसूचिरूपा भवति। अर्थात् वर्तुलाकारयोः रविभूबिम्बयोः समन्तात् कृतानां क्रमस्पर्शरेखाणां योगेन भुवः विरुद्धदिशि तमोमयी वृत्ताधारा दीर्घा सूची एका उत्पद्यते सा एव भूभा इति पदवाचिका। सा भूभा दीर्घतया चन्द्रकक्षामपि अतिक्रम्य बहिर्याति। यथाह भास्करः सिद्धान्तशिरोमणौ यत् भानुर्बिम्बपृथुत्वादप्रथुपृथिव्याः प्रभा हि सूच्यग्रा दीर्घतया शशिकक्षामतीत्य दूरं बहिर्याता इति। अतः उपयोगात् चन्द्रकक्षायां भूभायाः कियन्मानम् इति तत् साधनार्थम् अयम् आयासः क्रियते तावत् क्षेत्रेऽस्मिन् द्रष्टव्यं यत् स्पष्ट अ तथा स्प स्वरविशिष्ट स्प इति अ इति द्वे एकदरातलगते रविभूबिम्बयोः क्रमस्पर्शरेखे वर्तेते। तत्र र स्प इति रविबिम्बव्यासार्धं, र इति रविकेन्द्रं, भू इति भूकेन्द्रं, भू स्प इति भूव्यासार्धं, भूबिन्दोः रविव्यासार्धोपरि कृतो लम्बः भूल इति स्पर्शरेखा समानान्तरा। तेन भू स्प एकं तुल्यं भवति स्पष्टलम्बः। अतः भूव्यासार्धोनं रविव्यासार्धं तावत् भवति र लम्बः। भू र इति रविकर्णः, भू व इति चन्द्रकर्णः। व बिन्दोः भूव्यासार्धोपरि स्पर्शरेखा समानान्तरा व ल स्वरविशिष्टरेखा तदा स्प एकं ल स्वरविशिष्ट इति म व। अतः भू ल स्वरविशिष्ट ल इत्यनेन विरहितं भूस्पमानं ल स्वरविशिष्ट स्प वन अर्थात् व म तुल्यं भवति। अथ अत्रापि र भू ल भू व स्वरविशिष्ट ल इत्यनयोः द्वयोः जात्यत्रिभुजयोः साजात्यात् भू ल वन इत्यस्य मानं भवति भू व इत्यनेन गुणितं र ल भू र इत्यनेन भाजितम् अर्थात् रविव्यासार्ध भूव्यासार्धयोः अन्तरं चन्द्रकर्णेन गुणितं रविकर्णेन च भाजितम्। ततः भूस्प एकं भू ल स्वरविशिष्ट इत्यनेन विरहितम् इत्यस्य मानं भवति तावत् रविव्यासार्ध भूव्यासार्धयोरन्तरं
चंद्रकर्णेन गुणितं रविकर्णेन भाजितं यल्लब्धं तदपि भूव्यासार्धेन गुणितं तदा लब्धिः भवति स्वरविशिष्ट ल स्प एकतुल्य अर्थात म व तुल्यम्। अयमेव आचार्योक्त भूभाव्यासार्धः चंद्रकक्षास्थः। अतः अयं द्विगुणितः चंद्रकक्षास्थः भवति, व्यासः तावत् भूभाव्यासः भवति यत् रविव्यास भूव्यासयोरन्तरं चंद्रकर्णेन गुणितं रविकर्णेन भाजितं तथा च यल्लब्धं तया लब्ध्या रहितं भूव्यासः। अत्र रविव्यासः भूव्यासश्च चंद्रकक्षासम्बन्धिनौ एव उपयुक्तौ। अतः स्फुटस्वभुक्त्या गुणितौ मध्यगत्योद्धृतौ स्फुटौ इत्युक्तप्रकारेण चंद्रकक्षायां तावत् स्पष्टभूव्यासः भवति, चंद्रस्पष्टगत्या गुणितः भूव्यासः चंद्रमध्यमगत्या च भाजितः। एवमेव प्रकारेण स्पष्टरविव्यासः भवति, चंद्रस्पष्टगत्या गुणितः रविव्यासः चंद्रमध्यमगत्या च भाजितः। आभ्यां प्रथमस्वरूपोत्थापिते भूभाव्यासः भवति, स्पष्टचंद्रगत्या गुणितः भूव्यासः चंद्रमध्यमगत्या भाजितः। तथा च रविव्यास भूव्यासयोरन्तरेण गुणितं चंद्रकर्णः रविकर्णेन भाजितः तथा च यल्लब्धं तत्तु चंद्रस्पष्टगत्या गुणितं चंद्रमध्यमगत्या भाजितम्। एषा लब्धिः पूर्वोक्तलब्ध्या विरहितः। परं च चंद्रकर्ण इत्यस्य मानं तु भवति त्रिज्यया गुणितं मध्यमचंद्रयोजनव्यासार्धं चंद्रबिम्बव्यासार्धज्यया भाजितम्। तथा च रविकर्णस्य मानं भवति मध्यमरवियोजनव्यासार्धं त्रिज्यया गुणितं रविबिम्बार्धज्यया भाजितम्। आभ्याम् उत्थापितौ रविचंद्रकर्णौ तदा भूभाव्यासः भवति, चंद्रस्पष्टगत्या गुणितः भूव्यासः चंद्रमध्यमगत्या भाजितः इति प्रथमा लब्धिः। भूव्यासरविव्यासयोरन्तरं चंद्रस्पष्टगत्या गुणितं चंद्रमध्यमगत्या भाजितं तथा च चंद्रबिम्बज्या मध्यमचंद्रयोजन इत्यनेन भाजितात्। एवमेव प्रकारेण रविबिम्बज्या मध्यमरवियोजनव्यासेन भाजिता, अनेन गुणिता द्वितीया लब्धिः। तथा च यल्लब्धं तत्तु तया लब्ध्या विरहितं प्रथमा लब्धिः। अत्र आचार्येण वस्तुतः चंद्रस्पष्टगत्या गुणितभूव्यासः चंद्रमध्यमगत्या भाजितः अस्य सूची संज्ञा कृता। अथ यदि स्वल्पान्तरात् चंद्रमध्यमगतितुल्यैव चंद्रस्पष्टगतिः भवति तदा रविबिम्बज्यायाः मानं चंद्रबिम्बज्यायाः मानं च तुल्यं भवति। तदा भूभाव्यासः भवति मध्यमचंद्रयोजनव्यास तथा च मध्यमरवियोजनव्यासः। मध्यमरवियोजनव्यासेन भाजितः मध्यमचंद्रयोजनव्यासः यल्लब्धं तदपि रविव्यासभूव्यासयोः अन्तरेण गुणितं तथा च यल्लब्धं तया लब्ध्या विरहिता सूची। एतन्मितं भवति भूभाव्यासस्य मानम्। अस्मात् पूर्वोक्तविधिना कला आचार्यमतेन चंद्रकक्षायां भूभाबिम्बकला भवन्ति। अत्र सारांशरूपेण वयं वक्तुं शक्नुमः यत् ग्रहणगणितसाधनार्थं ग्रहबिम्बसाधनं सर्वदा एव कर्तव्यं, यतो हि मुख्यरूपेण सूर्यचन्द्रग्रहणौ ग्रहणे अस्माभिः साध्येते। अतः अनयोः द्वयोः बिम्बसाधनमपि आवश्यकं वर्तते। ग्रहबिम्बसाधनं विना ग्रहणं न वक्तुं शक्यते। ग्रहबिम्बस्यावलोकनविषये केचन अवधेयबिन्दवः सन्ति, यथा आकाशस्थग्रहबिम्बानां कलात्मकभागः समीपगतत्वे सति स्थूलबिम्बं, दूरगतत्वे सति सूक्ष्मबिम्बमिव अवलोक्यते। तथा च दृष्टिसूत्रं वा किरणसूत्रं सर्वदैव सरलमार्गेण व्रजति। एवमेव प्रकारेण योजनात्मकमानेन समीपे अल्पं तथा च दूरे एव अधिकं बिम्बं दृश्यते। ज्योतिर्दृग्दोषः क्षितिजस्थबिम्बस्याल्पः, खमध्यगतबिम्बस्य च अपेक्षया अधिकतरः भवति। एवमेव प्रकारेण ज्योतिर्दृग्दोषे अल्पे सति ग्रहबिम्बम् अधिकं, दृग्दोषे अधिके सति बिम्बम् अल्पं दृश्यते इति एव सर्वं वर्णितमस्ति पाठेऽस्मिन्। एवमेव उक्त्वा विरमामि। धन्यवादः।